शुभकामना। मम नाम अभिधा। अद्य अहम् एकं श्लोकं गायामि। सरल भाषा संस्कृतं, सरस भाषा संस्कृतं, सरल सरस मनोज्ञ मंगल देव भाषा संस्कृतं, मधुर भाषा संस्कृतं, मृदुल भाषा संस्कृतं, मृदुल मधुर मनोहरात् तत्तुल्य भाषा संस्कृतम्। अधुना अहं रावण विरचित शीर्षताण्डवस्तोत्रं गायामि। जटातविकलज्जलप्रवाह पाविपस्थले गले बलाम्यलाम्बिताम्बुजङ्गटुण्ड मालिकां डमड्डमड्डमड्डमड्डमड्निनादवादमार्वयां चकार चन्द्रताण्डवां तनोतु नः शिवः शिवम्। जटाकटाः सम्भ्रमन् भ्रमन्निलिम्प निर्झरे विलोलवीचिवल्लरे विराजमानमूर्धनि ध्वगद् जल्ललाटपट्ट पावके किशोर चन्द्रशेखरे रति प्रतीक्षणं मम। तराधरेन्द्र नन्दिनी विलास बन्धु बन्धुरस्फुगद्रुगत् सन्तति तनु प्रमोदमान मानसे कृपा कटाक्षधारिणी निरुद्धर धरापति क्वचित् दिगंबरे मनो विनोदने तुमस्तुनि। रावण केवल लंकाનો રાજા નહીં પણ એક મહાન વિદ્વાન પણ હતો। તે મહાવૈદિક જ્ઞાની ધરાવતો હતો, બ્રાહ્મણ તથા શિવનો ઉપાસક હતો। તે દ્વારા રચાયેલું સૌથી પ્રસિદ્ધ સ્તોત્રમ છે શિવતાંડવ સ્તોત્રમ, જે ઉચ્ચ કાવ્ય શૈલી અને છંદબદ્ધથી રચિત છે। રાષ્ટ્ર દેવો ભવ, રાષ્ટ્ર સદા પરમ સુખમ ને ન્યાયને લગતું એક શ્લોક। मम राष्ट्रमिदं मधुरं मधुरं, मम राष्ट्रमिदं सुखदं सुखदं, शुभभूमिमयं रम्यं रम्यं, मम राष्ट्रमिदं स्वर्गादधिकम्। संस्कृतं वदत संस्कृतं, लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि पठत संस्कृतं वदत संस्कृतं, लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि ज्ञानवैभवं वेदवाङ्मयं लसति भवभयापहारि यत्र मुनिविराजितं कीर्तिराजिता यस्य प्रणयनात् व्यासभास कालिदास बाण मुख्य कविभिः पठत संस्कृतं वदत संस्कृतं, लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि स्थानमूर्जितं यस्य मन्वते वाग्विचिन्तिका हि वाक्षु यस्य वीक्ष्यमधुरता नैव यद्विना जना विजानते भारतीय संस्कृतं सनातनादिकाम्बरं पठत संस्कृतं वदत संस्कृतं, लसत संस्कृतं चिरं गृहे गृहे च पुनरपि जयतु संस्कृतं संस्कृतिस्तथा संस्कृतस्य संस्कृतेश्च प्रणयनाच मनुकुलं जयतु संस्कृतं जयतु मनुकुलं, जयतु जयतु संस्कृतं जयतु जयतु मनुकुलं, पठत संस्कृतं वदत संस्कृतं, लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि। वयं सर्वे सख्यः स्मः। सहैव सर्व
सह भोजन भावात् रोदति वयं तव सहायं कुर्मः। सत्यम्, अहं मम फलं दास्यामि।